ॐ शिरो मे पातु मार्तण्डः कपालं रोहिणीपतिः मुखमङ्गारका पातु कण्ठं च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च। तिथयोष्ठो दिशः पान्तु नक्षत्राणि विपुः सदा अंसो राशिः सदा पातु योगश्च स्थैर्यमेव च। सुचिरायुः सुखी पुत्री युद्धे च विजयी भवेत् रोगात् प्रमुच्यते रोगी बन्धो मुच्येत बन्धनात्। श्रेयं च लभते नित्यं रिष्ठिस्तस्य न जायते यः करे धारये नित्यं तस्य रिष्टिर्न जायते। पठनात् कवचस्यास्य सर्वपापात् प्रमुच्यते मृतवत्सा च या नारी काकवन्ध्या च या भवेत् जीववत्सा पुत्रवती भव्यतेव न संशयः। एतां रक्षा न पठेत् यस्तु एङ्गस्पृष्ट्वापि वा पठेत्। ॐ शिरो मे पातु मार्तण्डः कपालं रोहिणीपतिः मुखमङ्गारका पातु कण्ठं च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च। तिथयोष्ठो दिशः पान्तु नक्षत्राणि विपुः सदा अंसो राशिः सदा पातु योगश्च स्थैर्यमेव च। सुचिरायुः सुखी पुत्री युद्धे च विजयी भवेत् रोगात् प्रमुच्यते रोगी बन्धो मुच्येत बन्धनात्। श्रेयं च लभते नित्यं रिष्ठिस्तस्य न जायते यः करे धारये नित्यं तस्य रिष्टिर्न जायते। पठनात् कवचस्यास्य सर्वपापात् प्रमुच्यते मृतवत्सा च या नारी काकवन्ध्या च या भवेत् जीववत्सा पुत्रवती भव्यतेव न संशयः। एतां रक्षा न पठेत् यस्तु एङ्गस्पृष्ट्वापि वा पठेत्।